ॐ स्वस्ति न इन्द्रो रुद्रश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टः नेमि स्वस्ति नो बृहस्पतिर्दधातु. याला शांतीपाठही म्हणतात, स्वास्ती वाचन सुद्धा म्हणतात. यानंतर गणेश अथर्वशीर्ष सुरू करावं. ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वखल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वमाम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्यस्तात् अवपुरस्तात् अवोत्तरोत्तात् अवदक्षिणत्तात् अवोच्चोद्वारतात् अवोधरोत्तात् सर्वतो मां पाहि पाहि समन्तात्. त्वं वाङ्मय स्वं चिन्मय त्वमानन्दमय स्वं ब्रह्ममय त्वं सच्चिदानन्दत्रियोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वजगदितं तत्त्वजायते सर्वजगदितं तत्त्वस्तिष्ठति सर्वजगदितं त्वयैलमेष्यति सर्वजगदितं त्वया प्रत्येति त्वं भूमिरापो नलो निलो नवचत्वारक वागपदानि त्वं वस्त्रत्रयातीतः त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारसितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायति नित्यं त्वं ब्रह्मा स्वं विष्णु स्वं रुद्र स्वं इन्द्र स्वं अग्नि स्वं वायु स्वं सूर्य स्वं चंद्रमा स्वं ब्रह्म भूर्भुवः सुरं गणादिं पूर्वमुच्चार्य वर्णादितरं तरम् अनुस्वार परन्तरः अन्धेरदूलसितं तारेण रुद्धम् एतत्तवमनुस्वरूपं गकार पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वार शान्तरूपं बिन्दुरुत्तररूपं नादसन्धानं सहितासन्धेः सैषा गणकविद्या गणकऋषिः निःसृतगायत्री छन्दः. ॐ गं गणपतये नमः. एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्. एकदन्तं चतुर्हस्तं पाशकोशमधार्णिं मृदं च वरदं हस्ते बिभ्राण मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानलिप्ताङ्गं रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् अविरभूतं च सुष्टात् प्रकृतिः पुरुषात् परम् एवं ध्यायेत् नित्यं स योगी योगिनावरः. नमो व्रातपतये नमो गणपतये नमो प्रथमपतये नमस्तेस्तु लंबोदराय एकदंताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमः. ओम श्री गणपती चरणार्पणमस्तु. ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वखल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वमाम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्यस्तात् अवपुरस्तात् अवोत्तरोत्तात् अवदक्षिणत्तात् अवोच्चोद्वारतात् अवोधरोत्तात् सर्वतो मां पाहि पाहि समन्तात्. त्वं वाङ्मय स्वं चिन्मय त्वमानन्दमय स्वं ब्रह्ममय त्वं सच्चिदानन्दत्रियोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वजगदितं तत्त्वजायते सर्वजगदितं तत्त्वस्तिष्ठति सर्वजगदितं त्वयैलमेष्यति सर्वजगदितं त्वया प्रत्येति त्वं भूमिरापो नलो निलो नवचत्वारक वागपदानि त्वं वस्त्रत्रयातीतः त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारसितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायति नित्यं त्वं ब्रह्मा स्वं विष्णु स्वं रुद्र स्वं इन्द्र स्वं अग्नि स्वं वायु स्वं सूर्य स्वं चंद्रमा स्वं ब्रह्म भूर्भुवः सुरं गणादिं पूर्वमुच्चार्य वर्णादितरं तरम् अनुस्वार परन्तरः अन्धेरदूलसितं तारेण रुद्धम् एतत्तवमनुस्वरूपं गकार पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वार शान्तरूपं बिन्दुरुत्तररूपं नादसन्धानं सहितासन्धेः सैषा गणकविद्या गणकऋषिः निःसृतगायत्री छन्दः. ॐ
गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशकोशमधारिणीं मृदं च वरदं हस्ते बिभ्राण मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तभाससं रक्तगन्धानलिप्ताङ्गं रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् अविरभूतं च सुष्ठुः प्रकृतिः पुरुषात् परम् एवं ध्यायेत् नित्यं स योगी योगिनावरः। नमो व्रातपतये नमो गणपतये नमो प्रथमपतये नमस्तेस्तु लंबोदराय एकदंताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमः। ओम श्री गणपति चरणार्पणमस्तु। ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वखल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वमाम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्यस्तात् अवपुरस्तात् अवोत्तरोत्तात् अवदक्षिणत्तात् अवोच्चोद्वारतात् अवोधरोत्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मय स्वं चिन्मय त्वमानन्दमय स्वं ब्रह्ममय त्वं सच्चिदानन्दत्रियोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वजगदितं तत्त्वजायते सर्वजगदितं तत्त्वस्तिष्ठति सर्वजगदितं त्वयैलमेष्यति सर्वजगदितं त्वया प्रत्येति त्वं भूमिरापोन्नलो निलो नवचत्वारकवागपदानि त्वं वस्त्रत्रयातीतः त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारसितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायति नित्यं त्वं ब्रह्मा स्वं विष्णु स्वं रुद्र स्वं इन्द्र स्वं अग्नि स्वं वायु स्वं सूर्य स्वं चंद्रमा स्वं ब्रह्म भूर्भुवः सुरं गणादिं पूर्वमुच्चार्य वर्णादितरं तरम् अनुस्वार परन्तरः अन्धेरदूरसितं तारेण रुद्धम् एतत्तवमनुस्वरूपं गकार पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वार शान्तरूपं बिन्दुरुत्तररूपं नादसन्धानं सहितासन्धेः सैषा गणकविद्या गणकऋषिः निःसृत गायत्री छन्दः। ओम गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशकोशमधारिणीं मृदं च वरदं हस्ते बिभ्राण मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तभाससं रक्तगन्धानलिप्ताङ्गं रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् अविरभूतं च सुष्ठुः प्रकृतिः पुरुषात् परम् एवं ध्यायेत् नित्यं स योगी योगिनावरः। नमो व्रातपतये नमो गणपतये नमो प्रथमपतये नमस्तेस्तु लंबोदराय एकदंताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमः। ओम श्री गणपति चरणार्पणमस्तु। ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वखल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वमाम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्यस्तात् अवपुरस्तात् अवोत्तरोत्तात् अवदक्षिणत्तात् अवोच्चोद्वारतात् अवोधरोत्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मय स्वं चिन्मय त्वमानन्दमय स्वं ब्रह्ममय त्वं सच्चिदानन्दत्रियोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वजगदितं तत्त्वजायते सर्वजगदितं तत्त्वस्तिष्ठति सर्वजगदितं त्वयैलमेष्यति सर्वजगदितं त्वया प्रत्येति त्वं भूमिरापोन्नलो निलो नवचत्वारकवागपदानि त्वं वस्त्रत्रयातीतः त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारसितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायति नित्यं त्वं ब्रह्मा स्वं विष्णु स्वं रुद्र स्वं इन्द्र स्वं अग्नि स्वं वायु स्वं सूर्य स्वं चंद्रमा स्वं ब्रह्म भूर्भुवः सुरं गणादिं पूर्वमुच्चार्य वर्णादितरं तरम् अनुस्वार परन्तरः अन्धेरदूरसितं तारेण रुद्धम् एतत्तवमनुस्वरूपं गकार पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वार शान्तरूपं बिन्दुरुत्तररूपं नादसन्धानं सहितासन्धेः सैषा गणकविद्या गणकऋषिः निःसृत गायत्री छन्दः। ओम
गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशकोशमदार्णिं मृदं च वरदमस्ते बिभ्राण मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तभाससं रक्तगन्धानलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् अविरभूतं च सुष्ठुः प्रकृतिः पुरुषात् परम् एवं ध्यायेत् नित्यं स योगी योगिनावरः। नमो व्रातपतये नमो गणपतये नमो प्रथमपतये नमस्तेस्तु लंबोदराय एकदंताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमः। ओम श्री गणपति चरणार्पणमस्तु। ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वखल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वमाम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरोत्तात् अवदक्षिणत्तात् अवोच्चोद्धारतात् अवोधरोत्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मय स्वं चिन्मय त्वमानन्दमय स्वं ब्रह्ममय त्वं सच्चिदानन्दत्रियोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वजगदितं तत्त्वजायते सर्वजगदितं तत्त्वस्तिष्ठति सर्वजगदितं त्वयैलमेष्यति सर्वजगदितं त्वया प्रत्येति त्वं भूमिरापो नलो निलो नवचत्वारक वागपदानि त्वं वस्त्रत्रयातीतः त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारसितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायति नित्यं त्वं ब्रह्मा स्वं विष्णु स्वं रुद्र स्वं इन्द्र स्वं अग्नि स्वं वायु स्वं सूर्य स्वं चंद्रमा स्वं ब्रह्म भूर्भुवः सुरं गणादिं पूर्वमुच्चार्य वर्णादितरं तरम् अनुस्वार परन्तरः अन्धेरदूरसितं तारेण रुद्धम् एतत्तवमनुस्वरूपं गकार पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वार शान्तरूपं बिन्दुरुत्तररूपं नादसन्धानं सहितासन्धेः सैषा गणकविद्या गणकऋषिः निःसृत गायत्री छन्दः। ओम गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशकोशमदार्णिं मृदं च वरदमस्ते बिभ्राण मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तभाससं रक्तगन्धानलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् अविरभूतं च सुष्ठुः प्रकृतिः पुरुषात् परम् एवं ध्यायेत् नित्यं स योगी योगिनावरः। नमो व्रातपतये नमो गणपतये नमो प्रथमपतये नमस्तेस्तु लंबोदराय एकदंताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमः। ओम श्री गणपति चरणार्पणमस्तु। ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वखल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वमाम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरोत्तात् अवदक्षिणत्तात् अवोच्चोद्धारतात् अवोधरोत्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मय स्वं चिन्मय त्वमानन्दमय स्वं ब्रह्ममय त्वं सच्चिदानन्दत्रियोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वजगदितं तत्त्वजायते सर्वजगदितं तत्त्वस्तिष्ठति सर्वजगदितं त्वयैलमेष्यति सर्वजगदितं त्वया प्रत्येति त्वं भूमिरापो नलो निलो नवचत्वारक वागपदानि त्वं वस्त्रत्रयातीतः त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारसितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायति नित्यं त्वं ब्रह्मा स्वं विष्णु स्वं रुद्र स्वं इन्द्र स्वं अग्नि स्वं वायु स्वं सूर्य स्वं चंद्रमा स्वं ब्रह्म भूर्भुवः सुरं गणादिं पूर्वमुच्चार्य वर्णादितरं तरम् अनुस्वार परन्तरः अन्धेरदूरसितं तारेण रुद्धम् एतत्तवमनुस्वरूपं गकार पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वार शान्तरूपं बिन्दुरुत्तररूपं नादसन्धानं सहितासन्धेः सैषा गणकविद्या गणकऋषिः निःसृत गायत्री छन्दः। ओम
गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशकोशमदार्णिं मृदं च वरदं हस्ते बिभ्राण मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तभाससं रक्तगन्धानलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् अविरभूतं च सुष्ठुः प्रकृतिः पुरुषात् परम् एवं ध्यायेत् नित्यं स योगी योगिनावरः। नमो व्रातपतये नमो गणपतये नमो प्रथमपतये नमस्तेस्तु लंबोदराय एकदंताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमः। ओम श्री गणपति चरणार्पणमस्तु। ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वखल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वमाम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्यस्तात् अवपुरस्तात् अवोत्तरोत्तात् अवदक्षिणत्तात् अवोच्चोद्वारतात् अवोधरोत्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मय स्वं चिन्मय त्वमानन्दमय स्वं ब्रह्ममय त्वं सच्चिदानन्दत्रियोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वजगदितं तत्त्वजायते सर्वजगदितं तत्त्वस्तिष्ठति सर्वजगदितं त्वयैलमेष्यति सर्वजगदितं त्वया प्रत्येति त्वं भूमिरापो नलो निलो नवचत्वारकवागपदानि त्वं वस्त्रत्रयातीतः त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारसितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायति नित्यं त्वं ब्रह्मा स्वं विष्णु स्वं रुद्र स्वं इन्द्र स्वं अग्नि स्वं वायु स्वं सूर्य स्वं चंद्रमा स्वं ब्रह्म भूर्भुवः सुरं गणादिं पूर्वमुच्चार्य वर्णादितरं तरम् अनुस्वार परन्तरः अन्धेरदूरसितं तारेण रुद्धम् एतत्तव मनुस्वरूपं गकार पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वार शान्तरूपं बिन्दुरुत्तररूपं नादसन्धानं सहितासन्धेः सैषा गणकविद्या गणकऋषिः निःसृत गायत्री छन्दः। ओम गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशकोशमदार्णिं मृदं च वरदं हस्ते बिभ्राण मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तभाससं रक्तगन्धानलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् अविरभूतं च सुष्ठुः प्रकृतिः पुरुषात् परम् एवं ध्यायेत् नित्यं स योगी योगिनावरः। नमो व्रातपतये नमो गणपतये नमो प्रथमपतये नमस्तेस्तु लंबोदराय एकदंताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमः। ओम श्री गणपति चरणार्पणमस्तु। ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वखल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वमाम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्यस्तात् अवपुरस्तात् अवोत्तरोत्तात् अवदक्षिणत्तात् अवोच्चोद्वारतात् अवोधरोत्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मय स्वं चिन्मय त्वमानन्दमय स्वं ब्रह्ममय त्वं सच्चिदानन्दत्रियोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वजगदितं तत्त्वजायते सर्वजगदितं तत्त्वस्तिष्ठति सर्वजगदितं त्वयैलमेष्यति सर्वजगदितं त्वया प्रत्येति त्वं भूमिरापो नलो निलो नवचत्वारकवागपदानि त्वं वस्त्रत्रयातीतः त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारसितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायति नित्यं त्वं ब्रह्मा स्वं विष्णु स्वं रुद्र स्वं इन्द्र स्वं अग्नि स्वं वायु स्वं सूर्य स्वं चंद्रमा स्वं ब्रह्म भूर्भुवः सुरं गणादिं पूर्वमुच्चार्य वर्णादितरं तरम् अनुस्वार परन्तरः अन्धेरदूरसितं तारेण रुद्धम् एतत्तव मनुस्वरूपं गकार पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वार शान्तरूपं बिन्दुरुत्तररूपं नादसन्धानं सहितासन्धेः सैषा गणकविद्या गणकऋषिः निःसृत गायत्री छन्दः। ओम
गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशकोशमदार्णिं मृदं च वरदं हस्ते बिभ्राण मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तभाससं रक्तगन्धानलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सुष्ठुः प्रकृतिः पुरुषात् परम् एवं ध्यायेत् नित्यं स योगी योगिनावरः। नमो व्रातपतये नमो गणपतये नमो प्रथमपतये नमस्तेस्तु लंबोदराय एकदंताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमः। ओम श्री गणपति चरणार्पणमस्तु। ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वखल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वमाम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्यस्तात् अवपुरस्तात् अवोत्तरोत्तात् अवदक्षिणत्तात् अवोच्चोद्वारतात् अवोधरोत्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मय स्वं चिन्मय त्वमानन्दमय स्वं ब्रह्ममय त्वं सच्चिदानन्दत्रियोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वजगदितं तत्त्वजायते सर्वजगदितं तत्त्वस्तिष्ठति सर्वजगदितं त्वयैलमेष्यति सर्वजगदितं त्वया प्रत्येति त्वं भूमिरापो नलो निलो नवचत्वारकवागपदानि त्वं वस्त्रत्रयातीतः त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारसितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायति नित्यं त्वं ब्रह्मा स्वं विष्णु स्वं रुद्र स्वं इन्द्र स्वं अग्नि स्वं वायु स्वं सूर्य स्वं चंद्रमा स्वं ब्रह्म भूर्भुवः सुरं गणादिं पूर्वमुच्चार्य वर्णादितरं तरम् अनुस्वार परन्तरः अन्धेरदूरसितं तारेण रुद्धम् एतत्तवमनुस्वरूपं गकार पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वार शान्तरूपं बिन्दुरुत्तररूपं नादसन्धानं सहितासन्धेः सैषा गणकविद्या गणकऋषिः निःसृत गायत्री छन्दः। ओम गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशकोशमदार्णिं मृदं च वरदं हस्ते बिभ्राण मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तभाससं रक्तगन्धानलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सुष्ठुः प्रकृतिः पुरुषात् परम् एवं ध्यायेत् नित्यं स योगी योगिनावरः। नमो व्रातपतये नमो गणपतये नमो प्रथमपतये नमस्तेस्तु लंबोदराय एकदंताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमः। ओम श्री गणपति चरणार्पणमस्तु। ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वखल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वमाम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्यस्तात् अवपुरस्तात् अवोत्तरोत्तात् अवदक्षिणत्तात् अवोच्चोद्वारतात् अवोधरोत्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मय स्वं चिन्मय त्वमानन्दमय स्वं ब्रह्ममय त्वं सच्चिदानन्दत्रियोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वजगदितं तत्त्वजायते सर्वजगदितं तत्त्वस्तिष्ठति सर्वजगदितं त्वयैलमेष्यति सर्वजगदितं त्वया प्रत्येति त्वं भूमिरापो नलो निलो नवचत्वारकवागपदानि त्वं वस्त्रत्रयातीतः त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारसितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायति नित्यं त्वं ब्रह्मा स्वं विष्णु स्वं रुद्र स्वं इन्द्र स्वं अग्नि स्वं वायु स्वं सूर्य स्वं चंद्रमा स्वं ब्रह्म भूर्भुवः सुरं गणादिं पूर्वमुच्चार्य वर्णादितरं तरम् अनुस्वार परन्तरः अन्धेरदूरसितं तारेण रुद्धम् एतत्तवमनुस्वरूपं गकार पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वार शान्तरूपं बिन्दुरुत्तररूपं नादसन्धानं सहितासन्धेः सैषा गणकविद्या गणकऋषिः निःसृत गायत्री छन्दः। ओम
गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशकोशमदार्णिं मृदं च वरदमस्ते बिभ्राण मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तभाससं रक्तगन्धानलिप्ताङ्गं रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् अविरभूतं च सुष्ठुः प्रकृतिः पुरुषात् परम् एवं ध्यायेत् नित्यं स योगी योगिनावरः। नमो व्रातपतये नमो गणपतये नमो प्रथमपतये नमस्तेस्तु लंबोदराय एकदंताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमः। ओम श्री गणपति चरणार्पणमस्तु। ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वखल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वमाम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्यस्तात् अवपुरस्तात् अवोत्तरोत्तात् अवदक्षिणत्तात् अवोच्चोद्वारतात् अवोधरोत्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मय स्वं चिन्मय त्वमानन्दमय स्वं ब्रह्ममय त्वं सच्चिदानन्दत्रियोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वजगदितं तत्त्वजायते सर्वजगदितं तत्त्वस्तिष्ठति सर्वजगदितं त्वयैलमेष्यति सर्वजगदितं त्वया प्रत्येति त्वं भूमिरापो नलो निलो नवचत्वारक वागपदानि त्वं वस्त्रत्रयातीतः त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारसितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायति नित्यं त्वं ब्रह्मा स्वं विष्णु स्वं रुद्र स्वं इन्द्र स्वं अग्नि स्वं वायु स्वं सूर्य स्वं चंद्रमा स्वं ब्रह्म भूर्भुवः सुरं गणादिं पूर्वमुच्चार्य वर्णादितरं तरम् अनुस्वार परन्तरः अन्धेरदूरसितं तारेण रुद्धम् एतत्तव मनुस्वरूपं गकार पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वार शान्तरूपं बिन्दुरुत्तररूपं नादसन्धानं सहिता सन्देहि सैषा गणकविद्या गणकृषिः निःसृत गायत्री छन्दः। ओम गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशकोशमदार्णिं मृदं च वरदमस्ते बिभ्राण मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तभाससं रक्तगन्धानलिप्ताङ्गं रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् अविरभूतं च सुष्ठुः प्रकृतिः पुरुषात् परम् एवं ध्यायेत् नित्यं स योगी योगिनावरः। नमो व्रातपतये नमो गणपतये नमो प्रथमपतये नमस्तेस्तु लंबोदराय एकदंताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमः। ओम श्री गणपति चरणार्पणमस्तु।